అందరూ కూర్చున్నాం కూర్చోవాలమ్మ ఒక సైడ్ ఎట్లా అవుతుందమ్మా ఆడ ఎందుకు అదే అటు దగ్గర కను కూర్చోవాలి దగ్గర కూర్చో. ఓం శ్రీ మహాగణాధిపతయే నమః. హరి ఓం. దీపం ప్రజ్వాల్య దీపారాధన ఇన్ని పదవాళ్ళు కాబట్టి ఇది తీసుకోండి. సార్ కట్టండి. ఇప్పుడు కట్టుకోండి. సరే నువ్వు కట్టేసి ेश्वराय ब्रह्मणस्पदानस्पन्नोतिवेति सागरं प्रणो देवी सरस्वती वाचेर्वतीवती दीनावतो आवदामहत्कारं नासारं सर्वसम्पदां योगाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते अयं मुहूर्तस्य मुहूर्तोऽस्तु मुहूर्तकाले नवानां नवग्रहाणामत्यतानुकूल्यतामदसिद्धिरस्तु गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः. विश्वेश्वरस्वाहा पारिशुद्ध्याः परिष्कृतं विष्णुं नित्यं सत्यं विश्वक्सेनं समाश्रये लाभस्तेषां जयस्तेषां ఎవరు మాట్లాడతామా ఇక్కడ లాభస్तेषां जयस्तेषां तेषां करावः तेषां जीवनश्यामो दीपं प्रज्वाल्य शुभं करोति कल्याणम् आरोग्यं धनसम्पदाम् शत्रुबुद्धि विनाशाय त्रिपतियोगी नमोस्तुते दीपं मे हरतु पापं दीपलक्ष्मी नमो. ओम केशवाय नमः. ओम नारायणाय नमः. ओम माधवाय नमः. ओम गोविंदाय नमः. ओम विष्णवे नमः. ओम मधुसूदनाय नमः. ओम त्रिविक्रमाय नमः. ओम वामनाय नमः. ओम श्रीधराय नमः. ओम ऋषिकेशाय नमः. ओम पद्मनाभाय नमः. ओम माधवाय नमः. ओम गोविंदाय नमः. ओम विष्णवे नमः. ओम मधुसूदनाय ओम संकर्षणाय नमः. ओम प्रद्युम्नाय नमः. ओम अनिरुद्धाय नमः. ओम लोकजाय नमः. ओम नारसिंहाय नमः. ओम अच्युताय नमः. ओम जनार्दनाय नमः. ओम उपेन्द्र महेश्वराभ्यां नमः. ओम शुचिपुरधरेश्वराभ्यां नमः. सर्वेभ्यो श्री वैष्णवेभ्यो महाजनेभ्यो नमः इति प्रणामपूर्वक नमस्कारं कुर्यात्. अंदरवंचे దండం పెట్టుకోండమ్మా. అక్షింతలు చేతుపట్టుకొని సంకల్పం गोविंद महाराज यज्ञाः अद्य ब्राह्मणः स्वेदराः कल्पे वैवस्वतमन्वन्तरे कलियुगे ग्रहोपादे दुर्गोत्सुको भारतवर्षे भारतखण्डे मेरो दक्षिणदिग्भागे श्रीरङ्गोत्तरप्रदेशे कृष्णा गोदावर्योः मध्यदेशे देवता भगवद्भागवताचार्य सन्निधौ अस्मिन्नोत्तमानस्य भगवान् विष्णुपुत्राणां मध्ये गोदामसंवत्सरे दक्षिणायने वर्षऋतौ भाद्रपदमासे पंचम्यां तिथौ शुभवासरे शुभनक्षत्रे एवं गुणविशेषविशिष्टायां शुभतिथौ यालकुलगोत्रोद्भवस्य सुभाषिनी नामदेशः करणि नामदेशः राजमौली नामदेशः आरण्य नामदेशः पुष्टि नामदेशः पराशरी गोत्रोद्भवस्य कुमार यमन नामदेशः रूबी कृष्ण नामदेशः शीर्षक गोत्रोद्भवस्य चतारामय नामदेशः पनीर नामदेशः साई अरविंद नामदेशः विधारिका नामदेशः लक्ष्मी सात्विक नामदेशः कौंडिन्य गोत्रोद्भवस्य सत्यनारायण नामदेशः वर्षकामूर्ति नामदेशः लक्ष्मी नामदेशः भक्त गोत्रोद्भवस्य विजय कुमार सुवर्ग नामदेशः सुमंत्र नामदेशः निधि प्रभा नामदेशः निधापत्न नामदेशः एदुर गोत्रोद्भवस्य एदिय श्रीकांत नामदेशः ज्योत्स्ना नामदेशः श्रेष्ठ नामदेशः भारत गोत्रोद्भवस्य भृगि विश्व सौरभ नामदेशः रसज्ञ गोत्रोद्भवस्य रसज्ञ नामदेशः अमरेंद्र नामदेशः अनुराधा नामदेशः कृष्णतेज नामदेशः अखंड गोत्रोद्भवस्य नागुल राकेश नामदेशः तुलसी नामदेशः अमित नामदेशः शिवस्य गोत्रोद्भवस्य प्रवीण चौहान नामदेशः जय चौहान नामदेशः जयकुमार चौहान नामदेशः नीलेश चौहान नामदेशः मयूरी चौहान नामदेशः ऋष्यशृंग गोत्रोद्भवस्य तापन सुरेश नामदेशः अमृता नामदेशः अजीत नामदेशः अत्रेय गोत्रोद्भवस्य एचुपूरी वेदव्यास नामदेशः निहारिका नामदेशः सामरसपाल गोत्रोद्भवस्य समयन्ति नामदेशः अदेय गोत्रोद्भवस्य विजित्वा नामदेशः सर्वेश कुमारी नामदेशः देवी नामदेशः रैदर गोत्रोद्भवस्य नरसिंह उद्योग नामदेशः हिम गौरी नामदेशः अधर्व जोश नामदेशः अदृत जोश नामदेशः परिपाल गोत्रोद्भवस्य महानादी नामदेशः सुप्रिया नामदेशः अफजल नामदेशः सामूहिकी नामदेशः जानकुल गोत्रोद्भवस्य पालवरी अनिल कुमार अनिल कपूर रेड्डी नामदेशः गिरीशा नामदेशः शिव कीर्तिका रेड्डी नामदेशः
मम स्वगृहे सर्वकार्येषु विजयत्वं पुत्र पौत्राभिवृद्ध्यर्थम् आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं कर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम् आध्यात्मिक आधिभौतिक आपत्रय निवारणार्थं अष्टलक्ष्मी दिनदिनादि विद्यर्थम अष्टलक्ष्मी श्रीनिवास विद्यर्थम महागणपति पूजा करिष्ये आडवारू मगवार చేతిలో పెట్టి ఓ చుక్క నీళ్ళు ओम श्री महागणाधिपतये नमः ध्यायामि शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे ओम श्री महागणाधिपतये नमः ध्यायामि ओम श्री महागणाधिपतये नमः रत्नखचित सिंहासनं समर्पयामि ఒకళ్ళు పువ్వు సమర్పించి స్వామికి దండం పెట్టుకోండమ్మా ओम श्री महागणाधिपतये नमः यज्ञोपवीतं धारयामि अक्षतलेसी దండం పెట్టుకోండి यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तात् आयुष्यमत्यं प्रथमं च शुभं यज्ञोपवीतं फलमस्तु तेजः ओम श्री महागणाधिपतये नमः सुवर्ण यज्ञोपवीतं धारयामि ओम श्री महागणाधिपतये नमः ऊर्ध्वकुण्डलां धारयामि अस्तु कुंकुम अक्षतలు సమర్పిస్తున్నాను స్వామికి దీపాన్ని పెట్టండి తీసి చేతులు తీసుకొని ఒకళ్ళు గంట కొట్టండమ్మా ఒకళ్ళు చూపించండి దశాంగం ఉగులో వేదం మనోహరం ధూపోయం ప్రతిగృహ్యనా ఓం శ్రీ మహాగణాధిపతయే నమః హరి ఓం పుష్పైశ్చ పూజయామి పూలేస్తూ ఉండండమ్మా ఓం సుముఖాయ నమః ఓం పూలేసే వాళ్ళు తోడుకుంటూ సమర్పిస్తూ ఉండండి ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम भुजगत्मिकाय नमः ओम लंबोदराय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम कालचन्द्राय नमः ओम हेरम्भाय नमः ओम स्कन्दपूर्वजाय नमः ओम श्री महागणाधिपतये नमः नानाविध अर्घल पत्र पुष्पाञ्जलिं समर्पयामि आदिपुरुषः सजातो वत्सरिष्ठतां पश्चात् भूमिमदोत्पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वदाः असन्तोऽस्यासीधाज्यं ग्रीष्मैत्यश्चरद्रविः सप्तास्यासत्तऋतयः त्रिसप्तः समितः कृताः देवायज्ञं सन्मानाः अवज्ञं पुरुषं वशुम् यज्ञं परिविशिष्टोक्षन्न पुरुषं जातमुद्गतः तेन देवा अयजन्त साध्या सन्तिर्षेष्ठये तस्मात् जाता सर्वहृतः ऋतस्सामानि जिग्निरे चन्द्रागन्धजिग्निरे अयुस्तस्मा अजायत यत्पुरुषं व्यदतुः अधिकाव्यकल्पयन् मुखं दिवस्य कौबाहो कावोरूपादा उच्यते ब्राह्मणस्य मुखमासीत् आहोरादिन्यः पुनः ऊरूरकस्य यद्वैश्यः अस्यागुं शूद्रो अजायत चन्द्रमामनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोभ्यो समवर्तत वेदाहमेदं पुरुषं महन्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन्यदास्ते धाता पुरस्ताच्चमुदाजहार चक्रप्रवृत्तान् विदिशस्य सस्तः वेश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्रादिरूपम् अश्विनौ व्याप्तम् इष्टं मणिषाणा ॐ मणिषाणा सर्वं मणिषाणा ॐ तत्सव्यं व्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुजेभ्यः ऊर्ध्वं धियातु भेषजं शन्नो अस्तुत्युपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् स्वामिకి సమర్పించి మనస్ఫూర్తిగా ఓం గజాననాయ నమః ఓం గణాధ్యక్షాయ నమః ఓం విఘ్నరాజాయ నమః ఓం వినాయకాయ నమః ఓం జయమాతుమరాయ నమః
ओम सुमुखाय नमः, ओम प्रमुखाय नमः, ओम षण्मुखाय नमः, ओम कृतिने नमः, ओम ज्ञानदीपाय नमः, ओम सुखनिधये नमः, ओम सुराध्यक्षाय नमः, ओम सुराधिपतये नमः, ओम महागणपतये नमः, ओम मान्याय नमः, ओम महामान्याय नमः, ओम ऋणात्मकाय नमः, ओम पुराणाय नमः, ओम पुरुषाय नमः, ओम पुरुषे नमः, ओम पुष्करिणे नमः, ओम पुण्यकृते नमः, ओम अग्रगण्याय नमः, ओम अग्रपूज्याय नमः, ओम अग्रगामिने नमः, ओम मंत्रकृते नमः, ओम चामीकरप्रभाय नमः, ओम सर्वस्मै नमः, ओम सर्वोपस्याय नमः, ओम सर्वकर्त्रे नमः, ओम सर्वनेत्रे नमः, ओम सर्वसिद्धिप्रदायकाय नमः, ओम सर्वसिद्धाय नमः, ओम सर्ववन्ध्याय नमः, ओम महाकालाय नमः, ओम महाबलाय नमः, ओम हेरंभाय नमः, ओम लंभजटिलाय नमः, ओम हस्वग्रीवाय नमः, ओम महोदराय नमः, ओम महोत्कटाय नमः, ओम महावीराय नमः, ओम मंत्रिणे नमः, ओम मंगलदायाय नमः, ओम प्रथमाचार्याय नमः, ओम प्राज्ञाय नमः, ओम प्रमोदाय नमः, ओम मोदकप्रियाय नमः, ओम श्रुतिमते नमः, ओम मतिमते नमः, ओम कामिने नमः, ओम अभिस्तवनत्रयाय नमः, ओम ब्रह्मचारिणे नमः, ओम ब्रह्मरूपिणे नमः, ओम ब्रह्मवेदिते नमः, ओम ब्रह्मवदिताय नमः, ओम विष्णवे नमः, ओम विष्णुप्रियाय नमः, ओम भक्तजीविताय नमः, ओम चितमंगलाय नमः, ओम ऐश्वर्यदाय नमः, ओम बृहद्यजाय नमः, ओम सिद्धसेविताय नमः, ओम विष्णुहत्रे नमः, ओम विघ्नहत्रे नमः, ओम विश्वनेत्रे नमः, ओम विराज्ये नमः, ओम स्वराज्ये नमः, ओम श्रीपते नमः, ओम वाक्पटे नमः, ओम श्रीमते नमः, ओम शृंगारिणे नमः, ओम श्रितवत्सराय नमः, ओम शुभप्रियाय नमः, ओम शीघ्रकारिणे नमः, ओम शाश्वताय नमः, ओम शिवानंदाय नमः, ओम बलोद्यताय नमः, ओम भक्तनिलये नमः, ओम भावगम्याय नमः, ओम भवात्मजाय नमः, ओम महते नमः, ओम मंगलदायिने नमः, ओम महेश्वराय नमः, ओम महिताय नमः, ओम सत्यधर्मिणे नमः, ओम सदाधाराय नमः, ओम सत्याय नमः, ओम सत्यवरात्मनाय नमः, ओम सुखांगाय नमः, ओम शुभ्रदंताय नमः, ओम शुभदाय नमः, ओम शुभविग्रहाय नमः, ओम पंचपातक विनाशिने नमः, ओम पार्वतीप्रिय नंदनाय नमः, ओम विश्वेशाय नमः, ओम विदुताभ्यपदाय नमः, ओम वीरवग्रहाय नमः, ओम कुमारगुरुवंध्याय नमः, ओम कुंजासुरवंदनाय नमः, ओम वल्लभवल्लभाय नमः, ओम भराभयंकराम्भुजाय नमः, ओम सुधाकलशहस्ताय नमः, ओम सुधाकरकलाधराय नमः, ओम पंचहस्ताय नमः, ओम गदानीशाय नमः, ओम पुरातनाय नमः, ओम वरसिद्धि विनायकाय नमः, ओम श्री महागणपतये नमः। नानाविध अर्गल पत्र पुष्पांजलिं समर्पयामि। पुष्पांजलि स्तोत्रं చేస్తాం। सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम अदपुरुषो हवै नारायणो कामयतः प्रजाकृते येति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशा रुद्रावस सर्वाणि च चन्द्रावन्ते नारायणादेव समुच्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते। ओम अगर्त्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः चक्रश्च नारायणः श्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः। नारायण एवेदं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः
न द्वितीयोऽस्ति क्वचित् य एवं वेद स विष्णुरेव भवति ॐ इत्यग्रेभ्यः वेद नम इति पश्चात् ॐ नमो नारायणायेति मन्त्रो वाचकः वैकुण्ठपुरं लोकं गमिष्यति तदितरं परं पुण्डरीकं विज्ञानगरम् अस्मादतिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनं सर्वभूतस्तमेकं नारायणं कारणरूपमकारब्रह्मम् एतदर्वशिरो यो धीते प्रातरदीयानो रात्रिकृतं पापं नाशयति सायमदीयानो दिवसकृतं पापं नाशयति माध्यमिकादित्यादिमुखो धीयानः पंचपादकोपपादकान् उच्यते सर्ववेदपारायण पुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् ఓక్షాం పరిచేక్షాం పళ్ళు కూడా ఇటు పెట్టమ్మా. పండు కూడా ముందు పెట్టేసి అమృతమస్తు అమృతోస్తు ఓం భూర్భువస్వః స్తోత్రవరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ అమృతమస్తు అమృతోస్తు ఒకసారి पुरुषं महन्तं आदित्यवर्णं प्रशस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते धाता भ्रष्टाच्यमुदारहारा चक्रप्रविद्वान् विदिशस्तभस्तः वेदाहमेदं पुरुषं महन्तं आदित्यवर्णं प्रशस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते धाता भ्रष्टाच्यमुदारहारा चक्रप्रविद्वान् विदिशस्तभस्तः श्रीकान्ताय कल्याणजयेन्द्रेक्षिणां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् अश्वत्थैस्तनकस्तूरिवासनाहस्ते श्रीभक्तिगिरिनाथाय देवराजाय मङ्गलम् अमरावतिकस्तूरीनन्दवाञ्छितौषधे यादवात्रिनिवासाय सतंपुत्राय मङ्गलम् नीलाचलनिवासाय नित्याय परमात्मने सुभद्राप्राणनाथाय जगन्नाथाय मङ्गलम् मङ्गलाशासनपरिहृताचार्य प्रोगमे सर्वैश्च पूर्वैराचार्ये नमो वैश्रवणाय पूर्वहे ओंकाराय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ओम तत्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्पुरो नमः अन्तस्य भूतेषु गुहायां विष्णुमूर्तिषु त्वमेकस्वं वशक्तारस्वं रुद्रस्वं ब्रह्मत्वं विष्णुत्वं प्रजापतिः ओम అంటే మళ్ళీ డిఫరెంట్ వీడియోస్
అట్లా